षोडशी कवचम् षोडशी कवचस्यास्य ऋषिर्देवो जनार्दनः छन्दोऽनुष्टुप् च विज्ञेयो मोक्षार्थं नियोगः स्मृतः उग्रामे हृदयं पातु कण्ठं पातु महेश्वरी उज्जटानयने पातु कर्णौ च विन्ध्यवासिनी ललाटे विशाखा पातु शाकिनी राकिनी तथा लाकिनी बाहुयुग्मम्बे पादो धिक्कारवासिनी अन्यन्याङ्गप्रत्यङ्गानि षोडशी पातु सन्ततम् धनदं भोगदं देवी आयुरारोग्यकारणम् यशस्यं नरनारयोस्तु मनोमीलनकारकम् मोक्षदं विघ्ननाशश्च नरनारीवशङ्करम् इति श्री षोडशी कवचं सम्पूर्णम्।